कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवते दशमस्कन्धे अथ विंशोऽध्याय। श्रीशुक उवाच तयोस्तदद्भुतं कर्म दावाग्नेर्मोक्षमात्मनः गोपास्त्रीभ्यः समाचक्षुः प्रलम्बवदमेव च गोपवृद्धाश्च गोप्यश्च तदुपाकर्ण्य विस्मिताः मेनिरे देवप्रवरौ कृष्णरामौ व्रजं गतौ ततः प्रावृत् सर्वसत्त्वसमुद्भवा विद्योतमानपरिधिर्विस्फूर्जितनभस्थला शान्तनीलाम्बुधिर्व्योम सविद्युस्तनयित्नुभिः अस्पष्टज्योतिराच्छन्नं ब्रह्मेव सगुणं बभौ अष्टौ मासान्निपीतं यद् भूम्याश्नोदमयं वशु स्वगोभिर्मोक्तुमारेभिः पर्जन्यः काल आगते तडिद्वन्तो महामेघाश्चण्डश्वसनवेपिताः क्रीडनं जीवनं यस्य मुमुचु करुणा इव तपकृशादेव मीडा आसीद्वर्षीयसीमहि यथैव काम्यस्तपसस्तनूषं प्राप्य तत्फलं निशामुखेषु खद्योतास्तमसा भान्ति न ग्रहा यथा पापेन पाखण्डा न हि वेदा कलौ युगे श्रुत्वा पर्जन्यनिनदं मण्डूका विसृजन् गिरः तूष्णीं शयाना प्राग्यद्वद् ब्राह्मणा नियमात्यये आसन् उत्पथवाहिन्यः क्षुद्रनद्योऽनुशुष्यतिः पुंसो यथा स्वतन्त्रस्य देहद्रविणसम्पदः हरिता हरिभिः सस्पैरिन्द्रगोपैश्च लोहिता उच्छिलीन्द्रकृतच्छाया नृडांशीरिव भूरभूत् क्षेत्राणि शस्यसम्पद्भिः कर्षकाणां मुदं ददुः धनिनामुपतापं च दैवाधीनमजानतां जलस्थलौकशः सर्वे नववारी निषेवया अविभ्रद्रुचिरं रूपं यथा हरिनिषेवया शरद्भिः सङ्गतः सिन्धुः चक्षुवे श्वसनोर्मिमान् अपक्वयोगिनश्चित्तं कामाक्तं गुणयुः यथा गिरयो वर्षधाराभिर्हन्यमाना न विव्यथुः अभिभूयमाना व्यसने यथा धोक्षजचेतसः मार्गा बभूवु सन्दिग्धास्तृणैच्छन्नाय संस्कृताः नाभ्यस्यमाना श्रुतयो द्विजैकालहता इव लोकबन्धुषु मेघेषु विद्युतश्चलसौहृदा स्थैर्यं न चक्रुकामिन्यः पुरुषेषु गुणेष्विव धनुर्वियति माहेन्द्रं निर्गुणं च गुणिन्यभात् व्यक्ते गुणव्यतिकरे गुणवान् पुरुषो यथा नरराजोडुपच्छन्नः स्वज्योत्स्नाराजितैर्घनैः अहमत्याभाषितया स्वभासा पुरुषो यथा मेघागमोत्सवाहृष्टाः प्रत्यनन्दशिखण्डिनः गहेषु तप्ता निर्वीणा यथाच्युतजनागमे पीत्वा पप्पादपापद्भिरासन्नानात्ममूर्तयः प्राक्षामास्तपसा श्रान्ता यथा कामानुसेवया सरस्वशान्तरोधस्सु न्यूषुरङ्गापि सारसाः ग्रहेष्वशान्तकृत्येषु ग्राम्या इव दुराशयाः जलोघे निर्विद्यन्त शेतवो वर्षतीश्वरे पाखण्डिनाम षड्वादैर्वेदमार्गा कलौ यथा व्यमुञ्चन् वायुभिर्नुन्ना भूतेभ्योऽथामृतं घनाः यथा शिशो विष्पतयः काले काले द्विजेदिताः एवं वनं तद्वर्षिष्टं पक्वखर्जूरजम्बुमत् गोपालैर्वृतोरन्तुं शबलप्राविशदहरिः धेनवो मन्दगामिन्य ऊधो भारेण भूयसा ययुर्भगवताहूता द्रुतं प्रीत्यास्तु नस्तनिः वनौकश प्रमुदिता वनराजिर्मरुच्युतः जलधारा गिरेर्नादान् आसन्ना ददशे गुहा
क्वचिद्वनस्पतिक्रोडे गुहायां चाभिवर्षति निर्विश्य भगवान् रेमे कन्दमूलफलाशनः दद्योदनं समानीतं शलायां सलिलान्तिके सम्भोजनीयैर्बुभुजे गोपैः शङ्कर्षणान्वितः शाद्वलो परिसंविश्य चर्वतो मीलिते क्षणान् तप्तान् वृषान् वत्सतरान् गाश्चशोदोभरश्रमाः प्राविट्श्रियं च तां वीक्ष्य सर्वभूतमुदावहां भगवान् पूजयाश्चक्रे आत्मशक्त्योपबर्हिताम् एवं निवसतोस्तस्मिन् रामकेशवयोर्व्रजे शरत्समभवद्व्यभ्रा स्वच्छाम्बौ परुषानिला शरदा नीरजोत्पत्त्या नीराणि प्रकृतिं ययुः द्रष्टानामिव चेतांसि पुनर्योगनिषेवया व्योम्नोब्दं भूतशावल्यं भुवपङ्कमपामलं शरज्जहाराश्रमिणां कृष्णे भक्तिर्यथा शुभं सर्वस्वं जलदाहित्वा विरेजुषौरवर्चसः यथा त्रिक्षणाशान्ता मुनयो मुक्तकिलविषा गिरयो मुमुचुस्तोयं क्वचिन्न मुमुचुः शिवं यथा ज्ञानामृतं काले ज्ञानिनो ददते न वा नैवाविदङ्क्षीयमाणं जलं गाधजले चराः यथायुरन्वहं क्षय्यं नरामूढा कुटुम्बिनः गाधवारिचरास्तापम् अविन्दशरदर्कजं यथा दरिद्रकृपणः कुटुम्ब्यविजितेन्द्रियः शनैः शनैर्जहूपङ्कं स्थलान्यामं च विरुधः यथाहं ममतां धीरा शरीरा दिश्वनात्मसु निश्चलाम्बुरभूतूष्णीं समुद्रशरदागमे आत्मन्युपरते सम्यग् मुनिर्व्यपुरपरतागमः केदारेभ्यस्तपो गृह्णन् कर्षकादृढसेतुभिः यथा प्राणे स्ववज्ञानं तन्निरोधेन योगिनः शरदर्कांशुजांस्तापान् भूतानामुडुपोहरत् देहाभिमानजम्बोधो मुकुन्दो व्रजयोषितां खमशोवत निर्मेघं शरद्विमलतारकं सत्त्वयुक्तं यथाचित्तं शब्दब्रह्मार्थदर्शनम् अखण्डमण्डलो व्योम्नि राजोडुगणैः यथा यदुपतिकृष्णो वृष्णिचक्राव्रतो भुवि आश्लिष्य शमशीतोष्णं प्रसूनवनमारुतं जनास्तापं जहुर्गोप्यो न कृष्णहृतचेतसः गावो मृगा खगा नार्यः तुष्पिण्य शरदाभवन् अन्वीयमाना स्ववृषैः फलैरीशक्रिया इव उद्रहशन्वारिजानि सूर्योत्थाने कुमुद्विना राज्ञा तु निर्भया लोका यथा दस्युन्विना नृप पुरग्रामे स्वाग्रणयेन् इन्द्रियैश्च महोत्सवैः बभौ भूपक्वशय्याड्या कलाभ्यां नितरां हरेः वणिक्मुनिनृपश्नाता निर्गम्यार्थान् प्रपेदिरे वर्षरुद्धा यथा सिद्धा स्वपिण्डान् काल आगते। जय जय स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे प्रावृट्शरद्वर्णनं नाम विंशोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्रीगोविन्दाय नमो